लाङ्गुडतहितासन्नं शृङ्गम्यां च विदारितं वेगेन काञ्चीदपुरं नादेन भ्रमणेन च निःश्वासपवनेनान्यं पातयामास भूतले निपात्य प्रमथानेकं अभ्यधावत सोऽसुर सिंहं हन्तु महादेव्या कूपं चक्रे ततोऽम्बिका सोऽपि कूपं महावीर्य चूरकर्ण महीतल शृङ्गं न पवमानौ च चिक्षेप चरणादत वेगभ्रमणविपूर्णा मयितस्य विसृजत लाङ्गुलेन हताशाब्दे प्लावयामास सर्वतः धृतशृङ्गविभिन्नश्च खण्डं खण्डं दुर्घना श्वासाध्वस्ता सदसो नेपतो नवसोदरा इति कोटसमात्मानः पापतन्तं महासुरं दृष्ट्वा स चन्द्रिकाकूपं तद्बुधाय तदा करो साकृत्यादशवैपाकं संबबन्ध महासुरं प्रत्याजवायसरूपं सोऽपि पद्मो महा।